श्रीगुरुभ्यो नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। इदानीं तर्कभाषायाम् अष्टमी कक्ष्या प्रत्यक्षलक्षणं प्रमाणानि चत्वारि इत्युक्तं। तत्र प्रथमं प्रमाणं लक्षयति अयं ग्रन्थभागः। तानि च प्रमाणानि चत्वारि। तथा च न्यायसूत्रं प्रत्यक्षानुमान उपमानशब्दाः प्रमाणानि इति। प्रमाणप्रमेय इत्यादिना गौतमेन न्यायदर्शने षोडशपदार्थाः उद्दिष्टाः। तेषु प्रथमोद्दिष्टं प्रमाणम्। एतावत्पर्यन्तं प्रमाणलक्षणमुक्तम्। इदानीं प्रमाणविभागः क्रियते। प्रमाणानि चत्वारि भवन्ति। कथमिदमुच्यते इत्युक्ते सूत्रकृता एव न्यायदर्शने इदं विभज्य उक्तं। प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि इति सूत्रेण। इदानीं तेषु चतुर्षु प्रमाणेषु मध्ये किं नाम प्रत्यक्षम् इत्याकाङ्क्षायां प्रत्यक्षलक्षणं निरूप्यते। अयं ग्रन्थभागः। किं पुनः प्रत्यक्षं? साक्षात्कारि प्रमाकरणं प्रत्यक्षम्। साक्षात्कारिणी च प्रमा सैव उच्यते या इन्द्रियजन्या। सा च द्विविधा सविकल्पक निर्विकल्पक भेदात्। तस्याः करणं त्रिविधं। कदाचित् इन्द्रियं, कदाचित् इन्द्रियार्थसन्निकर्षः, कदाचित् ज्ञानम् इति। प्रत्यक्षस्य किं लक्षणम् इत्युक्ते उच्यते साक्षात्कारि प्रमाकरणं प्रत्यक्षम्। करणं प्रमाकरणं प्रमाणम् इत्युक्तं। प्रमाणेषु प्रत्यक्षम् अन्यतमम्। अतः प्रमाकरणत्वम् इत्येतद् अत्र लक्षणे अन्तर्भवत्येव। कीदृशप्रमाकरणम् इत्युक्ते साक्षात्कारि प्रमाकरणं। साक्षात्कारि च तत् प्रमाकरणं च साक्षात्कारि प्रमाकरणम् इत्युक्ते साक्षात्कारो नाम अनुभवः। अनुभवः अस्य अस्ति इति अनुभवजन्यं ज्ञानं तदेव साक्षात्कारि इत्युच्यते। साक्षात्कारः अस्य अस्ति इति साक्षात्कारि। अर्ष आदित्वात् यमनिच् प्रत्ययः इनि प्रत्ययः। तत्र यद् साक्षात्कारजनकं ज्ञानं प्रमां जनयति तत्प्रमाणं प्रत्यक्षमित्यर्थः। तत्र साक्षात्कारिणी च प्रमा कीदृशी भवति इत्युक्ते साक्षात्कारिणी च प्रमा सैव उच्यते या इन्द्रियजा। इन्द्रियात् जायमाना इन्द्रियजा इन्द्रियजन्यम् इत्यर्थः ज्ञानं साक्षात्कारी इत्युच्यते। तज्ज्ञानं द्विविधं भवति सविकल्पक निर्विकल्पक भेदात्। प्रत्यक्षज्ञानम् इन्द्रियजन्यज्ञानम् इत्यर्थः। इन्द्रियजन्यज्ञानं सविकल्पकं भवति, कदाचित् निर्विकल्पकं भवति। सविकल्पकं नाम किं? विकल्पेन सह वर्तत इति सविकल्पकम्। निर्विकल्पकम् इत्युक्ते विकल्परहितं ज्ञानं। निर्गत विकल्पकं निर्विकल्पकं। यत्र विकल्पः गृह्यते ज्ञाने तज्ज्ञानं सविकल्पकं। यत्र विकल्पः न गृह्यते तज्ज्ञानं निर्विकल्पकं। विकल्पो नाम विविधः कल्पः विकल्पः। अनेकप्रकारकज्ञानम्। एकस्मिन् ज्ञाने
अनेके विषयाः भवन्ति चेत् ते विकल्पाः इत्युच्यन्ते। विकल्पाः यस्मिन् ज्ञाने भवन्ति तज्ज्ञानं सविकल्पकं। यस्मिन् ज्ञाने विकल्पा एव न भवन्ति, एकविधमेव ज्ञानं जायते, तत्र अन्यविषयकज्ञानं न भवति, अन्यधर्मः न भासते तस्मिन् ज्ञाने। तादृशज्ञानं निर्विकल्पकज्ञानम् इत्युच्यते। उदाहरणं ग्रन्थानुगुणं पश्यामः। अत्र निर्विकल्पकसविकल्पकभेदेन ज्ञानं द्विविधं भवति। प्रत्यक्षज्ञानं तस्याः करणं प्रत्यक्षं भवति। तत् त्रिविधं वर्तते प्रत्यक्षं। कीदृशमित्युक्ते कदाचित् इन्द्रियं। वस्तुतः एकं वस्तु इन्द्रियेण गृह्यते, इन्द्रिय अर्थसन्निकर्षेण गृह्यते। वस्तु घटः, अयं घटः इति ज्ञानं प्रत्यक्षं। कथं जायते तत् इत्युक्ते चक्षुषा घटसन्निकर्षेण। चक्षुरिन्द्रियसंयोगः घटेन सह भवति चेत् अयं घटः इति ज्ञानं जायते। तत्र ज्ञानमेकं कारणम्, इन्द्रियमेकं कारणम्, इन्द्रियजन्यसंयोगः, इन्द्रिय अर्थसंयोगः उभयमपि त्रयमपि कारणं भवति। एवञ्च प्रत्यक्षम् इति यद्भवति तत् त्रिविधं भवति। ज्ञानमपि प्रत्यक्षमित्युच्यते। अयं घटः इति ज्ञानं प्रत्यक्षमित्युच्यते। घटस्य इन्द्रियेण सन्निकर्षः अपि प्रत्यक्षमित्युच्यते। तद्वद् इन्द्रियमपि क्वचित् कदाचित् इन्द्रियं, कदाचित् इन्द्रियार्थसन्निकर्षः, कदाचित् ज्ञानम् इति कृत्वा त्रयमपि प्रत्यक्षज्ञानकरणमेव भवति, प्रमाकरणमेव भवति इति कृत्वा त्रयाणां प्रत्यक्षता वर्तते। तर्हि एकैकं कदा कदा कथं प्रत्यक्षत्वेन गृह्यते इत्युक्ते कदा पुनः इन्द्रियं कारणम् इत्युक्ते यदा निर्विकल्पकरूपा प्रमाफलं तदा इन्द्रियं करणम्। तथा हि कुत्रचित् प्रथमं प्रत्यक्ष अवसरे वस्तु केवलं गृह्यते। घटः दृष्टः, घटगतधर्मः न गृह्यते, केवलं घटः आकारः गृहीतः, घटाकारः अथवा वस्तु गृह्यते। इदं किञ्चित् इत्येव ज्ञायते, तस्य नाम घटः इति न ज्ञायते, तस्मिन् घटत्वम् इति धर्मः वर्तते इति न ज्ञायते, तत्र नीलरूपम् अस्ति इति न ज्ञायते। एवं रीत्या तद्गताः धर्माः प्रथमक्षणे न गृह्यन्ते। चक्षुस्सन्निकर्षेण चक्षुः यदा वस्तु सम्बध्नाति तदा केवलं वस्तु ज्ञानं जायते, तत्र वस्तुगतधर्मज्ञानं तु न ज्ञायते। तादृशं ज्ञानं निर्विकल्पकं ज्ञानम् इत्युच्यते। कथमित्युक्ते तथा हि आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन इन्द्रियाणां वस्तुप्राप्य प्रकाशकारित्वनियमात् ततः अर्थसन्निकृष्टेन इन्द्रियेण निर्विकल्पकं नाम जात्यादि योजनारहीनं वस्तुमात्र अवगाहि किञ्चिदिदम् इति ज्ञानं जन्यते। इदं निर्विकल्पकम् इत्युच्यते। कथं? प्रथमं पुरतः वर्तमानघटः अस्माभिः द्रष्टव्यः इत्युक्ते आत्मनि इच्छा भवति, घटमहं पश्यामि इति वा इति। तत्र इच्छया प्रयत्नः। कीदृशप्रयत्नः? आत्मा मनसा सम्बध्यते, अन्तरिन्द्रियेण मनसा सम्बध्यते। मनः अन्तरिन्द्रियं बहिरिन्द्रियेण चक्षुषा सम्बध्यते। आत्मा मनसा सम्बध्यते, मनः इन्द्रियेण सम्बध्यते इत्युक्ते बहिरिन्द्रियेण चक्षुषा सम्बध्यते। इन्द्रियम् अर्थेन, चक्षुरिन्द्रियं पुरतो वर्तमान अर्थेन
घटादिना सम्बध्यते ततः प्रत्यक्षं भवति। कीदृशप्रत्यक्षं? घट इति प्रत्यक्षं। तत्र अर्थसन्निकृष्टेन इन्द्रियेण, अर्थेन वस्तुना सन्निकृष्टेन सम्बद्धेन इन्द्रियेण चक्षुषा निर्विकल्पकं ज्ञानं जायते। तत्र वस्तुगताः धर्माः न केऽपि गृह्यन्ते, केवलं वस्तु गृह्यते। इत्युक्ते तत्र वस्तुनि धर्माः न भवन्ति इति नास्ति। निष्प्रकारकज्ञानं निर्विकल्पकम् इति तर्कसङ्ग्रहादिषु निरूप्यते। तेन निष्प्रकारकम् इत्युक्ते प्रकारतादिशून्यम् इति नास्ति। अत्र ज्ञाने प्रकारता न गृह्यते, अतः इदं ज्ञानं प्रकारता शून्यं, न तु घटः प्रकारशून्यः। घटः घटे घटत्वं तु सर्वथा भवत्येव। अस्माभिः गृहीतेपि अगृहीतेपि तद्गतधर्मः भवत्येव, परन्तु ग्रहणप्रक्रियायां प्रथमं वस्तु गृह्यते, अनन्तरं वस्तुगतधर्मः गृह्यते। अतः प्रथमक्षणे धर्मरहितवस्तु एव गृह्यते। द्वितीयादिक्षणेषु तत्र वर्तमानाः विविधकल्पाः, अयं घटः घटत्ववान् इति, अयं घटः नीलः इति, अयं घटः महान् इति, एवं रीत्या कम्बुग्रीवादिमान् इति तदाकारः इत्यादिरीत्या उत्तरोत्तरक्षणेषु तद्गतधर्माः एकैकशः भासन्ते। प्रथमक्षणे तु केवलं धर्मज्ञानं, तत्र धर्माः न गृह्यन्ते इति कृत्वा तत्र विकल्पः न गृहीतः इति निर्विकल्पकम् इत्युच्यते। विकल्परहितं ज्ञानं विकल्परहितं, वस्तु विकल्परहितं नास्ति। वस्तु सविकल्पकमेव भवति। तत्र वर्तमानाः धर्माः क्षणशः एकैकशः गृह्यन्ते। प्रथमं धर्मिग्रहणं भवति। तत्र धर्मिग्रहणे अयं घटः इति ज्ञाने अन्यविकल्पो नास्ति। घट इत्येव, अथवा घट इत्यपि न गृह्यते, प्रथमं किञ्चित् इति गृह्यते। अयं पुरोवर्तिपदार्थः कश्चन इति गृह्यते। तदेव निर्विकल्पकज्ञानम् इत्युच्यते। निर्विकल्पकज्ञानं नाम किम् इत्युक्ते नामजात्यादियोजनाहीनं वस्तु मात्र अवगाहि किञ्चिदिदम् इति ज्ञानं। केवलं वस्तुमात्रं गृह्यते, तस्य वस्तुनः नाम किमिति न ज्ञायते, तत्र का जातिरस्ति इति न ज्ञायते, कः गुणः अस्ति इति न ज्ञायते, का क्रिया वर्तते इति न ज्ञायते। एवञ्च नाम गुण क्रिया जात्यादिरहितं पुरोवर्ति किञ्चिदिदम् इत्येव प्रथमं ज्ञानं जायते। प्रथमक्षणे जायमानं ज्ञानं तद् ज्ञानमेव प्रत्यक्षम् इति वक्तव्यं। तस्य ज्ञानस्य इन्द्रियं करणं। तज्ज्ञानं कथं जातम्? इन्द्रियेण जायते। अतः इन्द्रिय अर्थसन्निकर्षः इत्युक्ते विना इन्द्रियसन्निकर्षो न भवति। इन्द्रियसन्निकर्षे सत्यपि अर्थो नास्ति चेत् इन्द्रियार्थसन्निकर्षो न भवति, ततः ज्ञानं न भवेत्। अतः प्रथमम् इन्द्रियं कारणम्, अनन्तरम् इन्द्रियार्थसन्निकर्षः कारणं, तदनन्तरम् अर्थः कारणम्। इन्द्रियम्, अर्थः, इन्द्रियार्थसन्निकर्षः इति त्रयमपि कारणं भवति। तज्ज्ञानमेव करणं भवति इति तादृशस्थलेषु। तस्य ज्ञानस्य इन्द्रियं करणं छिदाया इव परशुः। छेदनं क्रियते इत्युक्ते केन छेदनं क्रियते इत्युक्ते परशुना छिद्यते। वृक्षः अस्ति, शाखा छेत्तव्या, कथं छिद्यते? परशुं स्वीकृत्य शाखा छिद्यते। अतः छेदनस्य कारणं किं भवति इत्युक्ते परशुः। तद्वदेव घटः इति प्रत्यक्षस्य इन्द्रियं चक्षुः कारणं भवति। इन्द्रिय अर्थसन्निकर्षः अवान्तरव्यापारः। कथमिदं भवति इत्युक्ते तत्र अवान्तरव्यापारः आवश्यकः। इदानीं
परशुः छिनत्ति शाखाम् इत्युक्ते शाखा तत्र वर्तते, परशुः अत्र वर्तते, तावता छेदनक्रिया न भवति। कश्चन परशुं हस्तेन स्वीकृत्य उन्नम्य निपात्य बहुवारम् एवम् उपरि अधः परशुं चालयित्वा शाखां छिनत्ति। एवञ्च एतद् उन्नयन निपातनरूप कर्म अवान्तरव्यापार इत्युच्यते। तद्वदेव घटः इति प्रत्यक्षे इन्द्रियं चक्षुः कारणं, घट इति अर्थः कारणं, तावता घट इति ज्ञानं न भवति। इन्द्रियमस्ति, अन्यपदार्थं पश्यति, घटो अस्ति, चक्षुषा न सम्बध्यते, तदा घट इति ज्ञानं नोत्पद्यते। अयं घटः इति ज्ञानोत्पत्त्यर्थम् इन्द्रियस्य घटेन सन्निकर्षः आवश्यकः। अतः इन्द्रियार्थसन्निकर्ष एव अवान्तरव्यापारः। छिदाकरणस्य परशोः इव दारुसंयोगः। परशु स्वीकृत्य दारुणा सम्बध्यते, संयुज्यते, शाखायां निपात्यते, तदा परशोः दारुसंयोगो भवति। तद्वत् इन्द्रियस्य चक्षुषः घटेन सह सम्बन्धेन अयं घट इति ज्ञानं जायते। तत्र इन्द्रियं करणम्, इन्द्रियार्थसन्निकर्षः व्यापारः। निर्विकल्पकज्ञानं फलम्। तर्हि अस्य किं फलम् इत्युक्ते निर्विकल्पकज्ञानमेव फलं। कथं? परशोः इव छिदा। परशु अस्ति, परशुकरणं, तस्य करणमित्युक्ते साधनं, साधनं सर्वमपि केनचित् फलेनैव नियतं सम्बद्धं भवति। अत्र परशुरूप साधनं केन फलेन सम्बद्धम् इत्युक्ते छेदनेन फलेन सम्बद्धं। तद्वत् इन्द्रियम् अपि अयं घटः इति ज्ञाने निर्विकल्पकज्ञानग्रहणमेव इन्द्रियस्य तस्य फलम् इति कृत्वा प्रथमविधप्रत्यक्षम् इन्द्रियं प्रमाकरणं प्रत्यक्षम् इति निरूपितं। तदनन्तरम् इन्द्रियार्थसन्निकर्षः प्रत्यक्षं तत्करणं भवति इति। तत् कथमिदम् इति निरूप्यते। कदा पुनः इन्द्रियार्थसन्निकर्षः करणं? यदा निर्विकल्पक अनन्तरं सविकल्पकं ज्ञानं। कीदृशं? नामजात्यादियोजनात्मकं। तदपि कीदृशं? डित्थोऽयं, ब्राह्मणोऽयं, श्यामोऽयम् इति विशेषणविशेष्य अवगाहि ज्ञानम् उत्पद्यते। तदा इन्द्रियार्थसन्निकर्षः करणम्। इदानीं प्रथमक्षणे इन्द्रियम् अर्थेन घटेन सम्बध्यते, तत्र निर्विकल्पकज्ञानं जातं, केवलम् इदं किञ्चित् इत्येव ज्ञानं जायते। द्वितीयक्षणे अयं घटः इति ज्ञानं जायते, अनन्तरं तत्र घटे घटत्वं वर्तते, घटः घटत्ववान् इति ज्ञानं जायते, अनन्तरं घटे नीलरूपमस्ति इति नीलो घटः इति ज्ञानं जातम्। इत्येवं रीत्या तत्र अनेके कल्पाः, प्रकाराः, धर्माः गृह्यन्ते। यथा कश्चन मनुष्यः दृश्यते, पुरतः कश्चन मनुष्यः आगच्छति, सः कः इत्युक्ते न ज्ञायते, अयम् इत्येव ज्ञायते। अनन्तरं तस्य नाम ज्ञायते, अयं डित्थः इति तस्य नाम, अयं ब्राह्मणः, ब्राह्मणत्वधर्मयुक्तः, अयं श्यामः, श्यामवर्णविशिष्टः इत्येवं रीत्या विशेषणविशेष्यभावग्रहणं भवति। नाम विशेषणं, व्यक्तिः विशेष्यं, ब्राह्मणत्वं विशेषणम्, अयम् इति विशेषणं, ब्राह्मणः अयम् इति विशेष्यं, श्यामः इत्युक्ते श्यामवर्णः विशेषणम्, अयं श्यामः इति विशेष्यम्।
एवं रीत्या विशेष्य विशेषभाव विषयकज्ञानं विशिष्टं ज्ञानम् अत्र विशेषणमिति एकं कल्पः विशेष्यमिति एकः कल्पः अतः बहुविधकल्पाः विकल्पाः वर्तन्ते विविधाः कल्पाः वर्तन्ते इति कृत्वा तादृशविकल्पसहितं ज्ञानमिदं सविकल्पकं ज्ञानम् इत्युच्यते तत् द्वितीयक्षणादारभ्य भवति प्रथमक्षणे तु दर्शने किञ्चिदिदमित्येव ज्ञानं जायते तत्र नाम न ज्ञायते जातिः न ज्ञायते गुणः न ज्ञायते क्रिया न ज्ञायते पदार्थस्य कोऽपि धर्मः न गृह्यते अतः प्रथमक्षणे निर्विकल्पकज्ञानं द्वितीयादिक्षणेषु तत्तद्विकल्पाः गृह्यन्ते अतः निर्विकल्पकज्ञानम् अवान्तरव्यापारः तर्हि सविकल्पकज्ञाने कः व्यापारः निर्विकल्पकज्ञाने तु आत्मा मनसा संयुज्यते इत्यादिना आरभ्य इन्द्रियार्थसन्निकर्षः कारणमित्युक्तं सविकल्पकज्ञाने तु निर्विकल्पकज्ञानमेव अवान्तरकारणं कथं प्रथमं निर्विकल्पकज्ञानं जायते तदनन्तरं सविकल्पकज्ञानमिति कृत्वा सविकल्पकज्ञानात् पूर्वं जायमानं निर्विकल्पकज्ञानम् अवान्तरव्यापारो भवति सविकल्पकज्ञानं तस्य फलम् एवञ्च करणस्य व्यापारस्य किं फलमित्युक्ते अनेन सविकल्पकज्ञानं जायते इति फलम् अनन्तरं ज्ञानं करणमिति तृतीयमुक्तं पूर्वं तत् कथमित्युक्ते इदानीं निरूप्यते कदा पुनर्ज्ञानं करणं यदा उक्तसविकल्पकानन्तरं हान उपादान उपेक्षाबुद्धयो जायन्ते तदा निर्विकल्पकज्ञानं करणं सविकल्पकज्ञानम् अवान्तरव्यापारः हानादिबुद्धयः फलम् इति इदानीं तृतीयप्रकारः भवति ज्ञानं करणं प्रथमम् अयं घटः इति ज्ञानं नोत्पद्यते घटः इति वर्तते चक्षुः वर्तते चक्षुरिन्द्रियसन्निकर्षः वर्तते अनन्तरं किञ्चिदिदम् इति ज्ञायते तदनन्तरम् अयं घटः इति ज्ञायते अनन्तरं तत्र घटत्वम् इति धर्मः ज्ञायते अत्र नीलः इति वर्णः ज्ञायते एवं रीत्या निर्विकल्पकज्ञानात् अनन्तरं सविकल्पकज्ञानं जायते एतादृशज्ञानस्य किं फलं किमर्थमिदं सर्वम् आवश्यकम् इत्युक्ते घटं दृष्ट्वा यः कोऽपि गृह्णाति जलाहरणार्थं घटं गृह्णाति इदं मम आवश्यकम् इति अपेक्षते एवञ्च अपेक्षाबुद्धिः ज्ञानस्य फलम् एकस्य विषयस्य ज्ञानेन किं फलं तस्य उपयोगार्थं किल ज्ञानं घटः इति ज्ञायते किं क्रियते घटेन जलम् आनीयते जलाहरणे घटः उपयुज्यते इदं घटम् अमुं घटं गृह्णामि इति कृत्वा तस्य उपादानं स्वीकारः नो चेत् अयं घटो मम मास्तु इति निरासः निराकरणं हानं त्यागः तदपि तस्य फलम् अथवा ग्रहणमपि मास्तु त्यागोपि मास्तु उपेक्षाबुद्धिः अपेक्षापि नास्ति अनन्तरं निराशापि नास्ति मध्ये उपेक्षाबुद्धिर्भवति उपेक्षते किमिति अयं घटः भवतु घटश्चेत् मम किं मम तेन कार्यं किमपि नास्ति अहं घटं न स्वीकरोमि न वा त्यजामि इत्येवं रीत्या घटविषयक उदासीनबुद्धिर्जायते एवं रीत्या हान उपादान उपेक्षाबुद्धयः फलं कस्य ज्ञानस्य तत् कथं भवति इत्युक्ते निर्विकल्पकज्ञानात् सविकल्पकज्ञानाच्च भवति तत्र निर्विकल्पकज्ञानं तत्र करणं भवति यदा कदा पुनः ज्ञानं करणम् इत्युक्ते यदा उक्तसविकल्पकानन्तरं हान उपादान उपेक्षाबुद्धयो जायन्ते तदा निर्विकल्पकज्ञानं करणं तादृशस्थले प्रथमं यज्ञानं जायते निर्विकल्पकज्ञानं घटस्य इन्द्रियसन्निकर्षेण
किञ्चिदिदम् इति तज्ज्ञानं करणं भवति। सविकल्पकज्ञानम् अनन्तरं जायते। अयं घटः इति, अयं घटत्ववान् इति, अयं नीलवर्णविशिष्टः इति। इदं सर्वं व्यापारः भवति। व्यापारो नाम मध्ये जायमानक्रियाविशेषः। पूर्वज्ञानेन जायते, एतस्मात् अनन्तरज्ञानं जायते। व्यापारः इत्युक्ते तज्जन्यत्वे सति तज्जन्यजनकत्वं व्यापारः इत्युच्यते। इदानीं घटः निर्मातव्यः इत्युक्ते केवलं मृदा घटः निर्मातुं न शक्यते। कश्चन कर्ता निमित्तकारणानि स्वीकृत्य घटं निर्माति। तत्र काचित् प्रक्रिया भवति, अवान्तरप्रक्रिया। स एव व्यापारः इत्युच्यते। कथमित्युक्ते प्रथमं कस्मिंश्चित् चक्रे मृत् स्थापयित्वा तं भ्रामयति। भ्रमणार्थं दण्डं स्वीकरोति। तदा दण्डं चक्रेण योजयति। अतः दण्डचक्रसंयोगः, तद्वारा चक्रचालनं, चक्रचालनेन घटनिर्माणम्। एतादृशस्थले अवान्तरक्रिया चक्रभ्रमणम् इत्येतत् व्यापारो भवति। वस्तुतः चक्रभ्रमणार्थं कुलालः न प्रवृत्तः, घटनिर्माणार्थं प्रवृत्तः। मध्ये चक्रभ्रमणं करोति। किमर्थमिदम् इत्युक्ते घटनिर्माणार्थं। घटरूपफलमुद्दिश्य मध्ये मध्ये अनुष्ठीयमान क्रियाविशेषः सर्वोपि व्यापारो भवति। यतः दण्डेन चक्रभ्रमणं क्रियते, चक्रभ्रमणेन घटो भवति। एवञ्च चक्रभ्रमणस्य दण्डजन्यत्वं, दण्डजन्य घटजनकत्वम् इति कृत्वा व्यापारत्वं भवति इत्युच्यते। एवञ्च अत्र सविकल्पकज्ञानं व्यापारः। अस्य किं फलम् इत्युक्ते हानम्, उपादानम्, उपेक्षाबुद्धिः इति त्रयं तस्य फलम् इति। अनन्तरम् अथ कश्चित् आह सविकल्पकादीनाम् अपि इन्द्रियमेव करणं यावन्ति अवान्तर अलीकानि सन्निकर्षादीनि तानि सर्वाणि अवान्तरव्यापारः इति। एतद्रीत्या बहुदूरकल्पनं किमर्थं भो? सविकल्पकादीनामपि इन्द्रियमेव करणं। निर्विकल्पकज्ञानस्य इन्द्रियं करणमित्युक्तं, सविकल्पकज्ञानस्य निर्विकल्पकज्ञानं करणमित्युक्तम्। एवं रीत्या विचारभेदः किमर्थं? सर्वेषामपि अवान्तरव्यापारः सन्निकर्षादिकमेव भवतु। इन्द्रियसन्निकर्ष एव सर्वस्यापि अवान्तरव्यापारः। यावन्ति अवान्तरालीकानि सन्निकर्षादीनि तावन्ति सर्वाणि अवान्तरव्यापाराणि। सविकल्पकादीनामपि सर्वेषां, सविकल्पकस्य निर्विकल्पकस्य सर्वस्यापि ज्ञानस्य इन्द्रियमेव करणम् इत्युच्यताम्। अतः प्रत्यक्षस्य इन्द्रियं करणम्। मध्ये इन्द्रियार्थसन्निकर्षादिकं सर्वं यद्यद् भवति, अयं घटः इति ज्ञान उत्पत्तिपर्यन्तं मध्ये याः याः क्रियाः भवन्ति ताः सर्वा अपि व्यापारत्वेन गृह्यते, अवान्तरव्यापारत्वेन गृह्यताम् इति कश्चिदाह। कश्चिदित्युक्ते अन्यः कश्चित् दार्शनिकः। अस्माकं सः नाभिप्रायः। यतः वयं दार्शनिकाः, नैयायिकाः, वैशेषिकाश्च सर्वत्र वस्तु विश्लेषणपराः। तत् अयं घटः इत्युक्ते तावता वयं न तृप्ताः। घटः घटत्वधर्मवान्, घटः नीलरूपवान्, घटः पृथुबृध्नादि आकारवान् इत्येवं रीत्या अस्माकं तत्र विवरणम् अपेक्षते। विकल्पज्ञानादिकमपि सर्वम् अपेक्षते इति कृत्वा तदस्माकं मतं नास्ति, कश्चिद् वदति इति अस्वारस्यं प्रकटयति।
अस्माकं तु मते पूर्वोक्त एव विचारः इति कृत्वा प्रत्यक्षलक्षणमिदम् उक्तं। प्रत्यक्ष अवान्तरभेदाः निरूपिताः। साक्षात्कारी प्रमाकरणं प्रत्यक्षम् इति, सविकल्पकं निर्विकल्पकम् इति द्विविधा प्रत्यक्षं वर्तते इति शं। श्रीगुरुभ्यो नमः।